இப்ப கேக்குறது. சிதா भव्य मार्गा चिता भस्म सुष्यते चिता अभव्य मार्गाः नाम एतावत् अमङ्गलकरं मार्गं स्वीकृतवन्तः एवं चिता भस्म सुष्यन् नीतालाः इत्युक्ते तत्र भस्मना सूक्ष्मभूतं ललाटं निटालम् इत्युक्ते बालम् इत्यर्थः ललाटम् इत्यर्थः तादृश ललाट जडालाः जडायुक्ताः जडालाचु जडायुक्ताः किं स्फुटालापशून्याः श्रवणयोग्यं भाषणं कर्तुम् असमर्थाः नाम तेषां वचनं कर्णकठोरं भवति इत्यर्थः एवं एवम् अस्ति दिशाः निर्दहन्तः लोचनेन ते नावत् दर्शनेन एव अस्मान् दहन्ति तादृशाः अमी पिशाचाः इव पिशाचाः नाम पाषण्डिनः इव दिशासु भ्रमन्ति सर्वासु दिशासु पर्यटन्ति नाम भगवन्तं श्रीमन्नारायणं परित्यज्य भस्मधारिणः भूत्वा जडां धृत्वा श्मशानाग्निसदृशाः भूत्वा पिशाचाः इव भ्रमन्ति ते शैवाः इति अस्य श्लोकस्य अर्थः इदानीं किञ्च एषाम् अतिजुगुप्सिता रीतिः एतेषां रीतिः नाम अतीव निन्द्या तत्र रीतिर्वर्तते इति वर्णयति कथं पक्षीकृत्य गिरीशम् ఎవరైనా సార్ अरे पक्षीत्य गिरीशं सिद्ध्या रहिता मानहीनाश्च इच्छन्त्यधिगन्तुमिमे धनं जयं लिङ्गदर्शनेनैव स्वामिन् ते कथं सन्ति इति उक्तः मानेन मानम् इत्युक्ते अभिमानम् अभिमानेन तत्र नैयायिकानां पक्षः अत्र अभिमानरहितः इति एकः पक्षः अभिमानं विना फलं प्राप्नुवन्ति अभिमानं विना मानहीनाः एवं सिद्ध्यारहिताः फलप्राप्तिरहिताः वर्तन्ते इमे इमे नाम एते पाषण्डिनः किं कुर्वन्ति लिङ्गगिरीशं पक्षीकृत्य गिरीशं गिरीशं नाम शिवलिङ्गम् एव पक्षीकृत्य लिङ्गदर्शनेनैव धनञ्जयं नाम शिवस्य दर्शनेनैव तत्र धनञ्जयं धनञ्जयः नाम अग्निं प्राप्तुम् इच्छन्ति नाम श्लोकस्य अर्थः न सम्यक् अवगतः
किम् इत्युक्ते श्लोक इद अयं श्लोकः श्लेषालङ्कारश्लोकः कथमित्युक्ते अनुमानरहितम् अत्र अनुमानं नाम किं नैयायिकाः अनुमानं नाम किम् इति वदन्ति अनुमानं नाम किम् इत्युक्ते पण्डिव्याप्य धूमवानयं पर्वतः इति परामर्शः तैः अङ्गीकृतः नैयायिकैः तेन किं भवति पर्वतो वह्निमान् इति निश्चयो भवति तादृशः लिङ्गदर्शनेन धूमदर्शनेन पर्वतं पक्षीकृत्य पर्वतः इति पक्षीकृत्य इत्र कृत्वा किं कुर्वन्ति इत्युक्ते अग्निं प्राप्नुवन्ति इति एकः अर्थः द्वितीयः अर्थः अभिमानं विना फलप्राप्तये फलप्राप्तिपरामुखाः शङ्करमेव पूजयन्तः शङ्करमात्र पूजां कृत्वा अग्निं पातुं वाञ्छन्ति नाम श्मशाने पर्यटन्तः शिवसदृशाः जाताः शिवस्य साम्यं प्राप्ताः शैवाः इति अस्य श्लोकस्य अर्थः अवगतो वा श्लोकार्थः हलो पुनः एकवारं वर्णयतु स्वामिन् पुनः किम् इत्युक्ते एते तावत् किं कुर्वन्ति अभिमानेन रहिताः अभिमानरहिताः एवं फलनिष्पत्त्या फलप्राप्तिपर्यन्तं ते किं कुर्वन्ति तदपि न प्राप्नुवन्ति तर्हि किं कुर्वन्ति केवलं पाषण्डिनः ये किं कुर्वन्ति शिवलिङ्गस्य दर्शनेनैव शिवं पर्वतः इति मत्वा शिवलिङ्गदर्शनेनैव पर्वतः इति मत्वा इष्टदेवतात्वेन ते पूजां कुर्वन्ति एवम् उत्कर्षम् अग्निं प्राप्तुमिच्छन्ति नाम श्मशाने यदा शिवः वर्तते तदा एतेपि वर्तन्ते इति अस्य श्लोकस्य द्वितीयः श्लोकः किञ्चित् दीर्घवक्रनरनखरं करकल्प उद्धरं दैव बाहुयुगं ते शौचमाचरितुमप्यसमर्था नीचबुद्धिहृदया विहरन्ति एते शैवाः कथं सन्ति इति अस्मिन्नपि श्लोके वदति किमित्युक्ते दीर्घवक्रनखरं दीर्घं कुटिलं नखः हस्तेषु नखयुक्ताः एवं बाहुयुक्ता भुजद्वयं बाहुयुतं ते पाषण्डिनः उच्यवन्तः इतस्ततः भ्रमन्तः सन्ति करकल्पाः खरः इति शब्दस्य गर्दभः इत्यर्थः ते तावत् गर्दभ इव शौचमप्याचरितुम् असमर्थाः यदा गर्दभः शुद्धतां न जानाति पवित्रतां कर्तुम् असमर्थः यदा वर्तते तद्वत् असमर्थाः नीचबुद्धिहृदयाः नीचबुद्ध्या हृदयेन च विद्यमानाः विहरन्ति शैवाः एवमेव तिष्ठन्ति इति तत्र शिवानां विषये कृशाणुना एतादृशः महान् कोपः प्रदर्शितः विश्वावसुः विमृश्य किञ्चित् तिष्ठतु तत्र दोषः सत्यपि गुणमात्रस्वीकारः आवश्यकः इति वर्णयति गुणग्राहिणो नैते दूषणीयाः एतेषां कृते गुणो वर्तते अतः दूषणं न कर्तव्यम् इति वदति किं शीतोष्णजृम्भणसहेषु जितेन्द्रियेषु कठोपवास परिशुष्ककलेवरेषु पुण्यस्थलाटनपराकृतकिल्बिषेषु तानीः कानपि गुणान् जटिलेष्वमीषु स्वामिन् शीतोष्णजिम्बणसहेषु शीतं नाम अत्यन्तशैत्यं वर्षादिकाले यत् शैत्यं भवति तद् उष्णं नाम अत्यधिक उष्णम् आतप उष्णं तावत् काले भवति अतः शीतोष्णजिम्बणं जिम्बणसखेषु तत्सर्वं सहन्ते ते शैवाः शीतम् उष्णम् इत्यादिकं सहनं
एवं चितेन्द्रियेषु इन्द्रियाणां जयं प्राप्तवन्तः कथम् इत्युक्ते कष्टोपवास परिशुष्ककलेवरेषु प्रदोषं शिवरात्रि इत्यादि कालेषु ते उपवासं कृत्वा कृषीभूतकलेवरं शरीरं नाम सर्वेषां शरीरं कृशं जातं नाम तत्र स्थूलाः न भवन्ति कष्टोपवास परिशुष्ककलेवरे पुण्यस्थलाटनपदाकृतिकिल्बिषेषु पुण्यस्थलेषु पुण्यस्थलं नाम वाराणसी रामेश्वरम् इत्यादि क्षेत्रेषु यात्रार्थं भ्रमणं कुर्वन्तः तत्र पापं यैः यमीषु जटिलेषु वक्तुं न शक्यते नाम उपवासं कुर्वन्ति अनन्तरं इन्द्रियनिग्रहं कुर्वन्ति आतप शीत वर्षादि कालेष्वपि सर्वं सहन्ते नाम तीर्थयात्रादिकं ये कुर्वन्ति तेषां कृते दोषारोपणं कथं भवता क्रियते दोषारोपणं तेषाम् उपरि न कर्तव्यम् इति विश्वावसुः तेषां विषये कथयति अवगतं वा अवगतं स्वामी एतावत्पर्यन्तं तत्र वेदान्ती मतदर उक्तम् इदानीं ज्योतिषिकवर्णनं ज्योतिषज्ञाः कैम पुस्तकहस्ताः कल्यव उत्थाय तथा एव पर्यटन्ति पृच्छति क एते पञ्चाङ्गं हस्ते धृत्वा प्रातःकाले कल्ये नाम प्रातःकाले एव गृहं गृहं पर्यटन्तः वर्तन्ते के इति पश्यति कृष्णाणुः निपुणम् अवलोक्य परिहासेन वदति ज्योतिषात्रमगो ददौ बहुतरोत्सर्गापवादात्मभिः कल्लोलैर्निबिडे कणान् कतिपयान् लब्ध्वा कृतार्था इव दीर्घायुस्सुतसम्पदादिकतनैः दैवज्ञपाशा इमे गेगमनुप्रविश्य धनिनां मोहं मुहुः कुर्वते नाम ज्योतिषज्ञाः किं कुर्वन्ति इति अस्य श्लोकस्य अर्थः तत्र उच्यते किम् इत्युक्ते बहुतरोत्सर्गापवादादिभिः बहुतरं नाम सामान्यतया ज्योतिषज्ञाः किं कुर्वन्ति वयम् अस्माकं जातकं कृत्वा दत्वा तेषां सविधे वयं ददामः चेत् अपवादविशेषवचनानि अतिशय उत्सर्गापवादवचनानि नाम अत्यन्तम् एतत् समीचीनमस्ति अयं ग्रहः समीचीनतया नास्ति अतः अयं दोषः भवताम् अस्ति अतः एतत् कष्टं भवान् अनुभवति अतः अयं परिहारः कर्तव्यः इत्यादि कल्लोलैः कल्लोलः इत्युक्ते निबिड परिपूर्ण तरंगैः किं कुर्वन्ति ज्योतिषशास्त्रमहोददौ ज्योतिषशास्त्रम् इति यत् समुद्रं वर्तते शुभाशुभ फलप्रतिपादकं ग्रहनक्षत्रादीनां ज्ञापकं यत् वर्तते तत् कतिपयान् कणान् कानिचन अल्पल्पान् अपि लेशान् प्राप्य कृतार्थाः इव ते एव सर्वं जानन्ति ज्योतिषशास्त्रमर्मज्ञाः इतीव दैवज्ञपाशाः इत्युक्ते परमात्मनः अनुग्रहविषयीभूताः इति गेगं अनुप्रविश्य प्रतिगृहं गत्वा दीर्घायुः शुद्धसम्पदादिक भवतां दीर्घायुर्वर्तते सुतः सम्यक् वर्तते सम्पदधिकं लभ्यते इत्यादिकं धनिनां मुहुः मोहं कुर्वते धनिनां धनयुक्तानां कृते मोहम् उत्पादयन्ति इति यदि धनिनां सकाशे एवं मुहुर्वारं कुर्वते भाषणं करोति चेत् भविष्यत् कथनं करोति अयं ज्योतिषज्ञः इति अयं विद्वान् इति मत्वा ते धनिन किं कुर्वन्ति अधिकं धनं यच्छन्ति तस्य अवगतं वा अवगतं स्वामी अनन्तरं पिलिकति सततद्वा जन्मपत्रं जनानां फलति यदि तदानीं दर्शयत्यात्मदाक्ष्यं न फलति यदि लग्नं तट्टुरेवागमोघं हरति तन्निहैवम् तदैवज्ञपाशः पश्यन्तु
दैवज्ञपाशः ज्योतिषकाः अधमाः किं कुर्वन्ति जनानां सदसत् जन्मपत्रं लिखति जनानां नाम लिख्यते जन्मपत्रिका इति जन्मपत्रिका लेखनं कुर्वन्ति यथार्थफलज्ञापकं सद्वा असद्वा लिखति एवं यदि तदानीं फलति यदा तदानीं दैववशात् फलं लेखनानुगुणं फलप्राप्तिः इति भविष्यत् कथन चातुर्यं सः दर्शयति अहं पूर्वमेव उक्तवान् जानाति खलु एतत् भवतां कृते भवति भवतां ज्योतिष तत्र जातके अहम् उक्तवान् खलु इति वदति एवं दृष्ट्वा जन्मकालीन लग्नादिकं दृष्ट्वा अज्ञानत्वेन कथयति एवं रूपेण ज्योतिषज्ञाः भवन्ति इति अस्य श्लोकस्य विवरणमस्ति एतावत् पर्यन्तमस्तु सः विषयः धन्योऽस्मि स्वामी धन्योऽस्मि स्वामी।